शृङ्गक्ष्माभुन्निवासे शुकमुखमुनिभिः सेव्यमानाघ्रिपद्मे स्वाङ्गच्छाय विधूतामृतकर सुरराड्वाहने वाक्सवित्री शम्भुश्रीनाथमुख्यामरवर निकरैर्मोदत पूज्यमाने विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कल्यादौ पार्वतीश प्रवरसुरगणप्रार्थितश्रौतवर्त्म प्राबल्यं नेतु कामो यतिवर वपुषागत्ययां शृङ्गशैले संस्थाप्यार्चां प्रचक्रे बहुविधनुतिभिः सा त्वमिन्द्वर्धचूडा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। पापौघं ध्वंस्वयित्वा बहुजनिरचितं किं च पुण्यालिमारात् सम्पाद्यास्तिक्यबुद्धिं श्रुतिगुरुवचनेष्वादरं भक्तिदार्ढ्यम्। देवाचार्यद्विजादिष्वपि मनुनिवहे तावकीने नितान्तं विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। विद्यामुद्राक्षमालामृतघट विलसत्पाणिपाथो जजाले विद्यादानप्रवीणे जडबधिरमुखेभ्योऽपि शीघ्रं नतेभ्यः कामादीनान्तरान्मत्सहज रिपुवरान् देवि निर्मूल्य वेगात् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कर्मस्वात्मोचितेषु स्थिरतरधिषणां देहदार्ढ्यं तदर्थं दीर्घं चायुर्यशश्च त्रिभुवनविदितं पापमार्गाद्विरक्तिम् सत्सङ्गं सत्कथाया श्रवणमपि सदा देवि दत्त्वा कृपाब्धे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। मातस्त्वत्पादपद्मं न विविधकुसुमैः पूजितं जातु भक्त्या गातुं नैवाहमीशे जडमतिर लसस्त्वद्गुणां दिव्यपद्यैः मूके सेवाविहीनेऽप्यन्वुपम करुणामर्भकेम्बेव कृत्वा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शान्त्याद्या सम्पदो वितर शुभकरीर्नित्यतद्भिन्नबोधं वैराग्यं मोक्षवाञ्छामपि लघुकलय श्रीशिवा सेव्यमाने विद्यातीर्थादियोगिप्रवरकरसरोजात सम्पूजिताङ्घ्रे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। सच्चिद्रूपात्मनो मे श्रुतिमनन निदिध्यासनान्याशु मातः सम्पाद्य स्वान्तमेतद्रुचियुतमनिशं निर्विकल्पे समाधौ। तुङ्गातीराङ्गराजद्वरगृह विलसच्चक्रराजासनस्थे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शृङ्गक्ष्माभुन्निवासी शुकमुखमुनिभिः सेव्यमानाङ्घ्रिपद्मे स्वाङ्गच्छाय विधूतामृतकर सुरराड्वाहने वाक्सवित्री। शम्भुश्रीनाथमुख्यामरवर निकरैर्मोदत पूज्यमाने विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कल्यादौ पार्वतीश प्रवरसुरगणप्रार्थितश्रौतवर्त्म प्राबल्यं नेतु कामो यतिवर वपुषागत्ययां शृङ्गशैले संस्थाप्यार्चां प्रचक्रे बहुविधनुतिभिः सा त्वमिन्द्वर्धचूडा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। पापौघं ध्वंस्वयित्वा बहुजनिरचितं किं च पुण्यालिमारात् सम्पाद्यास्तिक्यबुद्धिं श्रुतिगुरुवचनेष्वादरं भक्तिदार्ढ्यम्। देवाचार्यद्विजादिष्वपि मनुनिवहे तावकीने नितान्तं विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। विद्यामुद्राक्षमालामृतघट विलसत्पाणिपाथो जजाले विद्यादानप्रवीणे जडबधिरमुखेभ्योऽपि शीघ्रं नतेभ्यः कामादीनान्तरान्मत्सहज रिपुवरान् देवि निर्मूल्य वेगात् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कर्मस्वात्मोचितेषु स्थिरतरधिषणां देहदार्ढ्यं तदर्थं दीर्घं चायुर्यशश्च त्रिभुवनविदितं पापमार्गाद्विरक्तिम् सत्सङ्गं सत्कथाया श्रवणमपि सदा देवि दत्त्वा कृपाब्धे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। मातस्त्वत्पादपद्मं न विविधकुसुमैः पूजितं जातु भक्त्या गातुं नैवाहमीशे जडमतिर लसस्त्वद्गुणां दिव्यपद्यैः। मूके सेवाविहीनेऽप्यन्वुपम करुणामर्भकेम्बेव कृत्वा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शान्त्याद्या सम्पदो वितर शुभकरीर्नित्यतद्भिन्नबोधं वैराग्यं मोक्षवाञ्छामपि लघुकलय श्रीशिवा सेव्यमाने विद्यातीर्थादियोगिप्रवरकरसरोजात सम्पूजिताङ्घ्रे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। सच्चिद्रूपात्मनो मे श्रुतिमनन निदिध्यासनान्याशु मातः सम्पाद्य स्वान्तमेतद्रुचियुतमनिशं निर्विकल्पे समाधौ। तुङ्गातीराङ्गराजद्वरगृह विलसच्चक्रराजासनस्थे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शृङ्गक्ष्माभुन्निवासी शुकमुखमुनिभिः सेव्यमानाघ्रिपद्मे स्वाङ्गच्छाय विधूतामृतकर सुरराड्वाहने वाक्सवित्री। शम्भुश्रीनाथमुख्यामरवर निकरैर्मोदत पूज्यमाने विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कल्यादौ पार्वतीश प्रवरसुरगणप्रार्थितश्रौतवर्त्म प्राबल्यं नेतु कामो यतिवर वपुषागत्ययां शृङ्गशैले। संस्थाप्यार्चां प्रचक्रे बहुविधनुतिभिः सा त्वमिन्द्वर्धचूडा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। पापौघं ध्वंस्वयित्वा बहुजनिरचितं किं च पुण्यालिमारात् सम्पाद्यास्तिक्यबुद्धिं श्रुतिगुरुवचनेष्वादरं भक्तिदार्ढ्यम्। देवाचार्यद्विजादिष्वपि मनुनिवहे तावकीले नितान्तम् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। विद्यामुद्राक्षमालामृतघट विलसत्पाणिपाथो जजाले विद्यादानप्रवीणे जडबधिरमुखेभ्योऽपि शीघ्रं नतेभ्यः। कामादीनान्तरान् मत्सहज रिपुवरान् देवि निर्मूल्य वेगात् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कर्मस्वात्मोचितेषु स्थिरतरधिषणां देहदार्ढ्यं तदर्थं दीर्घं चायुर्यशश्च त्रिभुवनविदितं पापमार्गाद्विरक्तिम्। सत्सङ्गं सत्कथाया श्रवणमपि सदा देवि दत्त्वा कृपाब्धे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। मातस्त्वत्पादपद्मं न विविधकुसुमैः पूजितं जातु भक्त्या गातुं नैवाहमीशे जडमतिर लसस्त्वद्गुणां दिव्यपद्यैः। मूके सेवाविहीनेऽप्यन्वुपम करुणामर्भकेम्बेव कृत्वा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शान्त्याद्या सम्पदो वितर शुभकरीर्नित्यतद्भिन्नबोधं वैराग्यं मोक्षवाञ्छामपि लघुकलय श्रीशिवा सेव्यमाने विद्यातीर्थादियोगिप्रवरकरसरोजात सम्पूजिताङ्घ्रे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। सच्चिद्रूपात्मनो मे श्रुतिमनन निदिध्यासनान्याशु मातः सम्पाद्य स्वान्तमेतद्रुचियुतमनिशं निर्विकल्पे समाधौ। तुङ्गातीराङ्गराजद्वरगृह विलसच्चक्रराजासनस्थे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शृङ्गक्ष्माभुन्निवासी शुकमुखमुनिभिः सेव्यमानाघ्रिपद्मे स्वाङ्गच्छाय विधूतामृतकर सुरराड्वाहने वाक्सवित्री। शम्भुश्रीनाथमुख्यामरवर निकरैर्मोदत पूज्यमाने विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कल्यादौ पार्वतीश प्रवरसुरगणप्रार्थितश्रौतवर्त्म प्राबल्यं नेतु कामो यतिवर वपुषागत्ययां शृङ्गशैले संस्थाप्यार्चां प्रचक्रे बहुविधनुतिभिः सा त्वमिन्द्वर्धचूडा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। पापौघं ध्वंस्वयित्वा बहुजनिरचितं किं च पुण्यालिमारात् सम्पाद्यास्तिक्यबुद्धिं श्रुतिगुरुवचनेष्वादरं भक्तिदार्ढ्यम्। देवाचार्यद्विजादिष्वपि मनुनिवहे तावकीले नितान्तम् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। विद्यामुद्राक्षमालामृतघट विलसत्पाणिपाथो जजाले विद्यादानप्रवीणे जडबधिरमुखेभ्योऽपि शीघ्रं नतेभ्यः कामादीनान्तरान् मत्सहज रिपुवरान् देवि निर्मूल्य वेगात् विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। कर्मस्वात्मोचितेषु स्थिरतरधिषणां देहदार्ढ्यं तदर्थं दीर्घं चायुर्यशश्च त्रिभुवनविदितं पापमार्गाद्विरक्तिम् सत्सङ्गं सत्कथाया श्रवणमपि सदा देवि दत्त्वा कृपाब्धे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। मातस्त्वत्पादपद्मं न विविधकुसुमैः पूजितं जातु भक्त्या गातुं नैवाहमीशे जडमतिर लसस्त्वद्गुणां दिव्यपद्यैः। मूके सेवाविहीनेऽप्यन्वुपम करुणामर्भकेम्बेव कृत्वा विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। शान्त्याद्या सम्पदो वितर शुभकरीर्नित्यतद्भिन्नबोधं वैराग्यं मोक्षवाञ्छामपि लघुकलय श्रीशिवा सेव्यमाने विद्यातीर्थादियोगिप्रवरकरसरोजात सम्पूजिताङ्घ्रे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। सच्चिद्रूपात्मनो मे श्रुतिमनन निदिध्यासनान्याशु मातः सम्पाद्य स्वान्तमेतद्रुचियुतमनिशं निर्विकल्पे समाधौ। तुङ्गातीराङ्गराजद्वरगृह विलसच्चक्रराजासनस्थे विद्यां शुद्धां च बुद्धिं कमलजदयिते सत्वरं देहि मह्यम्। इति शृङ्गेरी श्री। श्रीजगद्गुरु श्री सच्चिदानन्द शिवाभिनवनृसिंह भारती स्वामी विरचितं श्रीकमलजदयिताष्टकं सम्पूर्णम्।